ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ನಿನ್ನೆಯ ಅಮಾವಾಸ್ಯೆಯ ನಂತರ ಇವತ್ತು ಚಂದ್ರದರ್ಶನ. ಈ ಚಂದ್ರದರ್ಶನ ತುಂಬ ಅಪರೂಪದ್ದು, ವಿಶೇಷವಾದದ್ದು ಹಾಗೂ ಶಕ್ತಿಶಾಲಿಯಾದದ್ದು. ತುಂಬ ತಿಂಗಳ ನಂತರ ಇಂತಹ ಚಂದ್ರದರ್ಶನ ಬಂದಿದೆ. ಏಕೆಂದರೆ ಇವತ್ತು ಚಂದ್ರದರ್ಶನದ ಸಮಯದಲ್ಲಿ ಮೃಗಶಿರ ನಕ್ಷತ್ರವಿದೆ ಮತ್ತು ಮೃಗಶಿರ ನಕ್ಷತ್ರದ ದೇವರು ಚಂದ್ರದೇವರು. ಹಾಗಾಗಿ ಇವತ್ತು ಈ ಸೋಮಕುಬೇರ ಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು ಯಾರು ಭಕ್ತಿಯಿಂದ ಕೇಳ್ತಾರೋ ಅವರ ಎಲ್ಲ ಮನದಾಸೆಗಳು ತಕ್ಷಣ ಈಡೇರುತ್ತವೆ, ಮಾನಸಿಕ ಶಾಂತಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಮನೆಯಲ್ಲಿ ಜಗಳದ ವಾತಾವರಣ ಇದ್ರೆ ಅದು ಬಗೆಹರಿಯುತ್ತದೆ, ಅಪಾರ ಧನ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಹಾಗೂ ಜೀವನದಲ್ಲಿ ಸದಾ ಸುಖ ಸಮೃದ್ಧಿ ನೆಲೆಸಿರುತ್ತದೆ. ಮುಖ್ಯವಾಗಿ ಈ ಮಂತ್ರ ತುಂಬಾ ಕಡಿಮೆ ಸಮಯದಲ್ಲಿ ಧನಾಕರ್ಷಣೆ ಮಾಡುತ್ತದೆ. ನೀವೆಲ್ಲರೂ ಒಂದು ಮಾತನ್ನು ಕೇಳಿರಬಹುದು, ಎಡಗೈಯಲ್ಲಿ ಕೊಟ್ಟದ್ದು ಬಲಗೈಗೆ ಗೊತ್ತಾಗಬಾರದು ಎಂದು. ಹೀಗೆ ಏಕೆ ಎಂದು ಯಾವತ್ತಾದರೂ ಯೋಚಿಸಿದ್ದೀರಾ? ಈ ಮಾತಿನ ಅರ್ಥ, ನೀವು ಯಾರಿಗಾದರೂ ಒಳ್ಳೆಯದು ಮಾಡಿದರೆ ಅಥವಾ ಧನ ಸಹಾಯ ಮಾಡಿದರೆ ಬೇರೆಯವರಿಗೆ ಹೇಳಬಾರ್ದು ಅಂತ. ಹೀಗೆ ಯಾಕಂದ್ರೆ ನೀವು ಬೇರೆಯವರಿಗೆ ಸಹಾಯ ಮಾಡಿದ ವಿಷಯ ಜನರಿಗೆ ಗೊತ್ತಾದರೆ ಜನರು ನಿಮ್ಮನ್ನು ಹೊಗಳುತ್ತಾರೆ. ಹೀಗೆ ಹೊಗಳಿದಾಗ ನಿಮ್ಮ ಸಹಾಯಕ್ಕೆ ಫಲ ಸಿಕ್ಕಿದ ಹಾಗೆ ಆಗುತ್ತದೆ. ಆದರೆ ನೀವು ಸಹಾಯ ಮಾಡಿದ ವಿಷಯ ಯಾವ ಜನರಿಗೂ ಗೊತ್ತಾಗಲಿಲ್ಲದಿದ್ದರೆ ನಿಮಗೆ ಫಲವನ್ನು ದೇವರು ಕೊಡುತ್ತಾರೆ. ದೇವರು ಫಲ ಕೊಡುತ್ತಾರೆ ಅಂದರೆ ನಿಮಗೆ ತುಂಬಾ ಜಾಸ್ತಿ ಸಹಾಯದ ಅವಶ್ಯಕತೆ ಇದ್ದಾಗ ನಿಮಗೆ ದೇವರು ಸಹಾಯ ಮಾಡುತ್ತಾರೆ. ಹಾಗಾಗಿ ನೀವು ಯಾರಿಗಾದರೂ ಸಹಾಯ ಮಾಡಿದರೆ ಅದನ್ನು ಯಾರಿಗೂ ಹೇಳಲು ಹೋಗಬೇಡಿ. ನಿನ್ನೆ ನಾನು 3 ಪ್ರಶ್ನೆಗಳನ್ನು ಕೇಳಿದ್ದೆ. ಈಗ ಅದರ ಉತ್ತರವನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ. ಮೊದಲನೇ ಪ್ರಶ್ನೆ, ಜ್ಯೇಷ್ಠ ಅಮಾವಾಸ್ಯೆ ಯಾವ ಮಾಸದ ಕೊನೆಯ ದಿನ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ, ವೈಶಾಖ ಮಾಸ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ನಿರಂಜನ್ ಕುಮಾರ್ ಟಿವಿ. ಎರಡನೇ ಪ್ರಶ್ನೆ, ಸಾವಿತ್ರಿ ದೇವಿಯ ಪತಿಯ ಹೆಸರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ಸತ್ಯವಾನ್. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಸುರೇಶ್ ಕುಮಾರ್. ಮೂರನೇ ಪ್ರಶ್ನೆ, ಶನಿದೇವರು ಯಾವ ದೇವರ ಪರಮ ಭಕ್ತರು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ, ಶಿವದೇವರ ಪರಮ ಭಕ್ತರು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ರಮೇಶ ಕೆಎಸ್. ಸದಾ ಭಕ್ತಿ ಮಾಡ್ತಾ ಇರಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ. ಕುಬೇರ ದೇವರ ತಂದೆ ಯಾರು? ಎ, ಗೌತಮ ಮಹರ್ಷಿಗಳು, ಬಿ, ಅತ್ರಿ ಮಹರ್ಷಿಗಳು, ಸಿ, ವಿಶ್ರವ ಮುನಿಗಳು, ಡಿ, ಪುಲಸ್ತ್ಯ ಮುನಿಗಳು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸೋಮಕುಬೇರ ಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳೋಣ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಸೋಮಕುಬೇರ ಲಕ್ಷ್ಮಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಓಂ ಚಂದ್ರಾಯ ನಮಃ. ಶ್ರೀಂ ಕ್ರೀಂ ಓಂ ಕುಬೇರಲಕ್ಷ್ಮೀ ಕಮಲಾದೇವನಾಯೇ ಧನಾಕರ್ಷಿಣ್ಯೈ ಸ್ವಾಹಾ. ಓಂ ಚಂದ್ರಾಯ ನಮಃ. ಶ್ರೀಂ ಕ್ರೀಂ ಓಂ ಕುಬೇರಲಕ್ಷ್ಮೀ ಕಮಲಾದೇವನಾಯೇ ಧನಾಕರ್ಷಿಣ್ಯೈ ಸ್ವಾಹಾ. ಓಂ ಚಂದ್ರಾಯ ನಮಃ. ಶ್ರೀಂ ಕ್ರೀಂ ಓಂ ಕುಬೇರಲಕ್ಷ್ಮೀ ಕಮಲಾದೇವನಾಯೇ ಧನಾಕರ್ಷಿಣ್ಯೈ ಸ್ವಾಹಾ. ಓಂ ಚಂದ್ರಾಯ ನಮಃ. ಶ್ರೀಂ ಕ್ರೀಂ ಓಂ ಕುಬೇರಲಕ್ಷ್ಮೀ ಕಮಲಾದೇವನಾಯೇ ಧನಾಕರ್ಷಿಣ್ಯೈ ಸ್ವಾಹಾ. ಓಂ ಚಂದ್ರಾಯ ನಮಃ. ಶ್ರೀಂ ಕ್ರೀಂ ಓಂ ಕುಬೇರಲಕ್ಷ್ಮೀ ಕಮಲಾದೇವನಾಯೇ ಧನಾಕರ್ಷಿಣ್ಯೈ ಸ್ವಾಹಾ. ಓಂ ಚಂದ್ರಾಯ ನಮಃ. ಶ್ರೀಂ ಕ್ರೀಂ ಓಂ ಕುಬೇರಲಕ್ಷ್ಮೀ ಕಮಲಾದೇವನಾಯೇ ಧನಾಕರ್ಷಿಣ್ಯೈ ಸ್ವಾಹಾ. ಓಂ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा। ॐ चन्द्राय नमः। श्रीं क्रीं ॐ कुबेरलक्ष्मी कमलादेवनाये धनाकर्षिण्यै स्वाहा।